नमस्कार मित्राणि शुभसन्ध्या। बाल्यात् एव वयं पञ्चतन्त्रविषये पठितवन्तः। पञ्चतन्त्रातः ये कथाः सङ्गृहीताः सन्ति, ताः कथाः अपि वयं स्वमातृभाषया अथवा आङ्ग्लभाषया अपि पठितवन्तः। किन्तु पञ्चतन्त्रमध्ये किम् अस्ति, तस्य सारं किम् अस्ति, तस्य मङ्गलाचरणं कीदृशमस्ति, पुनश्च अत्र एतस्मात् सन्दर्भात् कीदृशाः प्रश्नाः परीक्षासु अपि आगच्छन्ति, एतेषु सर्वेषु विषयेषु अद्य वयं चर्चां कुर्मः। पञ्चतन्त्रस्य संक्षिप्तं परिचयं प्राप्नुमः। केवलम् OSSTT अथवा काण्ट्राक्ट् हैस्कूल् टीचर् अथवा शिक्षाशास्त्रीप्रवेशपरीक्षा सीटेट् निमित्तं न, इतोपि ये खलु +3 अथवा +2 मध्ये पठन्ति तेषामपि पाठ्यक्रमे पञ्चतन्त्रम् इति विषयः अस्ति। अतः सर्वेषां कृते एतद् सत्रम् अत्यन्तम् उपयोगी अस्ति। यदि भवन्तः सम्यक् सत्रमिति चिन्तयन्ति, अग्रे अपि प्रसारयन्तु, शेर् कुर्वन्तु। आरम्भं कुर्मः पञ्चतन्त्रविषये। इदानीं पर्यन्तं भवन्तः यदि नूतनः सन्ति, यदि टेलिग्राम् मध्ये PDF निमित्तं न प्रविष्टवन्तः, तर्हि इदानीमेव टेलिग्राम् मध्ये प्रविशन्तु। पञ्चतन्त्रस्य सम्पूर्णम् अहं PDF तत्र प्रेषयिष्यामि। पुनश्च इन्स्टाग्राम् मध्ये अपि फालो कुर्वन्तु, ततः भवन्तः क्विज् पुनश्च संस्कृतक्षेत्रे यत्र यत्र नियुक्तयः आगच्छन्ति तेषां सन्दर्भे अपि सूचना तत्र प्रेषयामि एव। एतत् किञ्चित् प्रारम्भिकसमये पश्यन्तु। काव्यं वाक्यं रसात्मकं काव्यम् इति एकं काव्यस्य सन्दर्भे एकम् उक्ति प्रसिद्धम् अस्ति। काव्यमपि द्विविधं भवति, एकं भवति दृश्यम्, अन्यम् एकं भवति श्रव्यं। दृश्यम् इत्युक्ते तत्र मुख्यरूपेण आगच्छति दृश्यमध्ये नाटकादि। पुनश्च श्रव्यमध्ये किम् अस्ति, गद्य अस्ति, पद्य अस्ति। गद्यस्य कश्चन भागः एव भवति एव कथा, आख्यायिका इति। इदानीं किञ्चित् कथासाहित्यविषये सामान्यरूपेण दृष्ट्वा अग्रे वयं पञ्चतन्त्रं प्रति गच्छामः। यतोहि पञ्चतन्त्रं कश्चन भागः अस्ति एव। पञ्चतन्त्रं कञ्चन भागं भवति एव कथासाहित्यस्य। तत्र कथाः सन्ति एव। कथासाहित्यस्य यदि वयं पश्यामः चेत् चत्वारः भेदाः सन्ति कथासाहित्यक्षेत्रे। एकं भवति अद्भुतकथा, लोककथा, कल्पितकथा, पशुकथा। अत्र यदि वयं पश्यामः चेत् इदानीं किं कल्पितकथा पुनश्च पशुकथा एव उपलभ्यते। पशुकथा इत्युक्ते पशूनां चरित्रम् आधारीकृत्य यः कथा, तः एव पशुकथा। तद्वदेव लोककथा, लोकसमाजेषु यः कथा प्रचलति तः कथा एव लोककथा। इत्युक्ते भिन्नभिन्नस्थाने यथा चिन्तयन्तु, एकस्य स्थानस्य जनपदस्य इतिहासं नीत्वा एका कथा भवति। भिन्नभिन्नग्रामे भिन्नभिन्नकथाः भवन्ति, ग्रामस्य इतिहासं भवति, तदेव उच्यते लोककथा इति। कल्पितकथा इत्युक्ते कल्पनां कृत्वा वक्तव्यं। यथा इदानीन्तनचलच्चित्राणि सन्ति, कल्पनामेव तत्र सम्पूर्णं भवति, अथवा सीरियल् चलच्चित्रात् पूर्वमेव दर्शयति यत् एषा कथा कल्पिता अस्ति इति। पशुकथा इत्युक्ते पशूनां चरित्रम् आधारित्य एव कथा एव। तद्वदेव केचन नाम काश्चन कथाः सन्ति, यथा शूकसन्तप्ति, यस्य रचनाकारः हेमचन्द्रः। पञ्चतन्त्रं तु जानन्ति एव, एतस्य रचनाकारः पण्डितविष्णुशर्मा। बृहत्कथा गूढान्यः, कथामञ्जरी खेमेन्द्रः, कथासरित्सागरः सोमदेवः। सर्वे एव कथासाहित्यस्य एकः एकः अंशः एव वर्तन्ते। अग्रे पश्यन्तु। सम्प्रति पञ्चतन्त्रस्य विषये सामान्यरूपेण पश्यामः एव। पञ्चतन्त्रे पञ्चतन्त्राः सन्ति, इत्युक्ते पञ्चविभागाः। प्रथमे अस्ति मित्रभेदः, द्वितीये अस्ति मित्रसम्प्राप्ति, पुनश्च तृतीये काकोलुकीयः, लब्धप्रणाशः, अपरिचितकारकम्। एतेषां विषये अग्रे विस्तृतरूपेण चर्चां कुर्मः। कस्मिन् भागे कति कथाः सन्ति, कति श्लोकाः सन्ति, कुत्र कस्य विषये रचना अस्ति इत्यादि विषये अग्रे चर्चां कुर्मः। प्रश्नः अस्ति एव, पञ्चतन्त्रे कति तन्त्राः सन्ति इत्युक्ते पञ्चतन्त्राः भवन्ति। एकं भवति मित्रभेदः, मित्रसम्प्राप्ति, काकोलुकीयः, लब्धप्रणाशः, अपरिचितकारकम्। एवं प्रकारेण पञ्चतन्त्राः सन्ति एव। ग्रन्थस्य रचनाकारः अस्ति एव विष्णुशर्मा, पण्डितविष्णुशर्मा। जानन्ति एव किमर्थं रचनां करोति, अग्रे एव चर्चा तत्र बिन्दुः अस्ति एव। पूर्वं किम् आसीत्, महिलारूप इत्यस्य राज्ञा भवति एव अमरशक्ति इति। अमरशक्ति नामकः एकः राजा भवति, तस्य पुत्रत्रयं भवति। एकं भवति बहुशक्ति, रुद्रशक्ति, अनन्तशक्ति। त्रयः पुत्राः मूर्खाः सन्ति एव। इदानीं मूर्खपुत्रान् नाम ज्ञानं प्रदातुं, मूर्खपुत्राः सन्ति ते कथं विद्वान् भविष्यन्ति, तदर्थं सः सर्वदा नाम चिन्तयति, सर्वदा एव चिन्तनं करोति। एकस्मिन् दिने सः किं करोति, सर्वे तस्य ये केपि सचिवाः सन्ति, मन्त्रिणः सन्ति, तान् आहूय एकवारं वदति, भवन्तः मम पुत्रान् एव पाण्डित्यपरायणं कुर्वन्तु, अहं बहु किमपि दास्यामि इति, बहु धनं दास्यामि इति। सर्वे चिन्तयन्ति किं कुर्मः, व्याकरणशास्त्रं पाठयामः अथवा अर्थशास्त्रं पाठयामः, नीतिशास्त्रं पाठयामः, किं पाठयामः।
अन्ते सर्वे नाम चिन्तयन्ति पंडित विष्णुशर्माम् आह्वयन्ति, पंडित विष्णुशर्मामेव वदन्ति भवान् एव एतत् कार्यं करोतु इति। तस्मिन् समये राजा अमरशक्ति अपि वदति विष्णुशर्मां, यदि मम पुत्रान् यदि भवान् सम्पूर्णं पाण्डित्यं ददाति तर्हि अहं मम राज्यस्य अर्धभागं दास्यामि। तस्मिन् समये विष्णुशर्मा वदति अत्यन्तज्ञानी अस्ति, अतः सः चालेञ्ज् तत्र नयति, वदति अहं षड्मासाभ्यन्तरे तव पुत्रान् ज्ञानी करिष्यामि, विद्वान् कारयिष्यामि, यदि कर्तुं न शक्नोमि तर्हि अहं मम नाम एव परिवर्तयिष्यामि इति। तावदेव सः चालेञ्ज् दत्वा एव गच्छति एव। सम्पूर्णं यदि वयं पञ्चतन्त्रग्रन्थं यदि पश्यामः तत्र गद्यम् अस्ति, पद्यम् अस्ति। याः याः कथाः सन्ति ताः कथाः गद्यरूपेण सन्ति, नीतिश्लोकाः पद्यरूपेण सन्ति। इत्युक्ते कथं बालानां चरित्रम् उत्तमरूपेण भविष्यति तदर्थं गद्यरूपेण कथाः सन्ति, नीतिवाक्यानि श्लोकरूपेण एव सन्ति एव। तदेव अस्ति, प्रायतः कथाभागम् अस्ति, गद्यम् एव पद्यं भवति एव, नीतिपूर्णश्लोकाः एव। अग्रे गच्छामः। एतद् ज्ञातवन्तः एव। इतः प्रश्नः, नैकाः प्रश्नाः भवितुम् अर्हन्ति। पञ्चतन्त्रे कति भेदाः सन्ति, पञ्चतन्त्रस्य रचनाकारः कः अस्ति, एतस्य नाम अमरशक्तेः कति पुत्राः सन्ति, एवं प्रकारेण बहवः प्रश्नाः भवितुम् अर्हन्ति। अग्रे पश्यन्तु। पञ्चतन्त्रविषये अन्यमेकम् अस्ति एव। पञ्चतन्त्रस्य भिन्नभिन्नसमये तस्य अनुवादं बहुपरिमाणेन अभवत् एव। प्रारम्भिकसमये एव षष्ठशतके एव सिरिया इति नाम सिरिया पुनश्च पल्लवी, एतत् नाम भाषाद्वयमस्ति, तया भाषा अभवत् एव, सिरिया पुनश्च पल्लवी। पल्लवी इत्युक्ते इदानीन्तन पार्सीभाषा, तदानीन्तन किम् आसीत् एव, पार्सीभाषायाम् एव पल्लवीभाषा इति आसीत्। पल्लवी अथवा सिरिया भाषाद्वारा अभवत्। परवर्ती समये किम् अभवत्, अष्टमशतके आर्बी भाषया, एकादशशतके हिब्रू भाषया, पुनश्च त्रयोदशशतके स्पेनिस्, तदनन्तरं षोडशशतके लाटिन् पुनश्च अङ्ग्रेजी भाषया एव अभवत् एव। एतस्य उपजीव्य किम् अस्ति इत्युक्ते सम्पूर्णपञ्चतन्त्रं यदा विष्णुशर्मा रचनां करोति तस्मिन् समये सः ऋग्वेद अथवा छान्दोग्य उपनिषदम् एव दृष्ट्वा एव रचनां करोति इति बहूनां मतं भवति। मुख्यरूपेण यदि पश्यामः चेत् अत्र षड् मुख्यकथाः सन्ति। अनन्तरम् एव 69 एव उपकथाः सन्ति। इत्युक्ते उपकथा इत्युक्ते वक्तुम् अर्हन्ति एव, उपकथाः सन्ति। उपकथा इत्युक्ते लघुकथा इति, मुख्यकथा अंशः एव 97। अतः आहत्य कथानां संख्या भवति 75 इति, 75 कथाः सन्ति एव। तत्र षड् मुख्यकथाः पुनश्च 96, क्षम्यतां 96 इति अहम् उक्तवान् एव, 69 एव, क्षम्यतां 69 एव उपकथाः सन्ति एव। अतः आहत्य संख्या का अस्ति एव 75। एतयोः मेलनं करोतु एव आहत्य संख्या भवति एव 75 एव। श्लोकानां संख्या पश्यति चेत् 1103 इत्युक्ते 1103 एव श्लोकाः एव सन्ति एव। एतद् इदानीम् अस्ति एव पञ्चतन्त्रस्य मङ्गलाचरणं। बहुवारं प्रश्नमपि आगच्छति एव एतत् सन्दर्भे। पञ्चतन्त्रस्य यद् मङ्गलाचरणम् अस्ति तद् स्रग्धराछन्देन एव रचितम् अस्ति। वाक्यमेकमेव अहं श्रावयामि। ब्रह्मा रुद्रकुमारो हरिवरुण यम बर्हिरीवो कुबेर। अत्र स्रग्धराछन्दे किं भवति, 7 वर्णान् एव विभाज्यं कृत्वा एव वक्तव्यम् अस्ति। ब्रह्मा रुद्रो कुमारो 7 भवति एव, हरिवरुणो यमो वा अत्र पुनश्च 7 भवति एवं प्रकारेण एव स्रग्धराछन्देन वक्तव्यम् अस्ति एव। अत्र मङ्गलाचरणद्वयं भवति। एतत्तु प्रारम्भिकसमये प्रथमं मङ्गलाचरणम् अस्ति। द्वितीयं मङ्गलाचरणं पश्यन्तु। मनवे वाचस्पतये शुक्रायो पराशरायो समुतायो चाणक्यायो च विदुषे नमस्ततो नवशास्त्रकर्तृभ्यो। अत्र अस्ति आशीर्वादात्मक, एकं भवति नमस्कारात्मक। प्रारम्भिकसमये अस्ति आशीर्वादात्मक, एतद् आशीर्वादात्मकमङ्गलाचरणमस्ति। अन्यमेकम् अस्ति यद् भवति नमस्कारात्मक। इतः ज्ञातुं नाम अत्र मङ्गलाचरणद्वयमस्ति, एकम् आशीर्वादात्मक, द्वितीयम् अस्ति नमस्कारात्मक इति वक्तुं शक्नुमः एव। कदाचित् प्रश्नः अपि आगन्तुम् अर्हति, पञ्चतन्त्रे कति मङ्गलाचरणानि सन्ति, तत्र मङ्गलाचरणद्वयम् इति भवन्तः वक्तुं शक्नुवन्ति। पुनश्च प्रथममङ्गलाचरणम् आशीर्वादात्मकः अस्ति, द्वितीयं मङ्गलाचरणं नमस्कारात्मकः अस्ति। अत्र अन्तिमं श्लोकं यदस्ति तद्भवति एव मन्त्रे तीर्थे द्विजे देवे दैविज्ञे भेषजे गुरु
यादृशी भावना यस्य सिद्धि भवति तादृशी। एतद् अन्तिमं श्लोकं भवति एव। अतः मङ्गलाचरणद्वयं पुनश्च अन्तिमं श्लोकं किमस्ति एतद् ज्ञातवन्तः एव। अग्रे इतः परं वयं पश्यामः पञ्चतन्त्रस्य विषये संक्षेपेण एव प्रत्येकतन्त्राणां विषये अपि सामान्यरूपेण चर्चां कुर्मः एव। पञ्चतन्त्रे नाम पञ्चतन्त्राः सन्ति, यथा मित्रभेदः, मित्रसम्प्राप्ति, पुनश्च काकलुकीयः, लब्धप्रणासः, अपरिखितकारकम्। एवं प्रकारेण पञ्चतन्त्रे पञ्चभागाः सन्ति, विभागाः सन्ति इति वक्तुं शक्नुमः। पञ्चतन्त्रम् इति तन्त्राः सन्ति इति अपि वक्तुं शक्नुमः एव। प्रारम्भिकसमये पश्यन्तु मित्रभेदः शब्दं दृष्ट्वा एव भवन्तः इत्युक्ते प्रथमतन्त्रस्य नाम अस्ति मित्रभेदः इति। मित्रभेदम् इति शब्दं श्रुत्वा भवन्तः ज्ञातुं पारयन्ति नाम तन्त्रे किं भवितुम् अर्हति। अस्मिन् तन्त्रे अथवा अस्मिन् भागे मित्रता मध्ये शत्रुता अथवा मित्रयोः मध्ये यत् कपटं भवति तदैव अत्र अधिकाधिकः एव दृश्यते एव। उभयोः मित्रयोः मध्ये एव यद् शत्रुता सृष्टिः भवति, अनन्तरम् एकस्य मित्रस्य मृत्युः भवति, एतस्मिन् विषये अत्र चर्चां भवति। अत्र यदि पश्यामः मित्रभेदे 22 उपकथाः सन्ति, पुनश्च 461 श्लोकाः सन्ति एव। 461 श्लोकाः सन्ति, 22 उपकथाः। संस्कृतेन वदामः चेत् 61+400 श्लोकाः, 22 उपकथाः अत्र सन्ति एव। प्रारम्भिकसमये अत्र किं भवति, यदि भवन्तः सम्पूर्णं नाम मित्रभेदम् इति प्रथमतन्त्रं पठन्ति चेत् तथा भवन्तः ज्ञास्यन्ति। राज्यस्य एकः राजकुमारः नाम किं तत्र सञ्जीवकः नामकः वृषभं नीत्वा एव वने गच्छति। गमनकाले सञ्जीवकः वृषस्य किं भवति, पादे आघातः भवति। अनन्तरं सः तमेव वृषभं तत्रैव परित्यक्त्वा अग्रे गच्छति। अनन्तरं तत्र वने यः राजा अस्ति, पिङ्गलकः इति राजा अस्ति, पिङ्गलकः सिंहः पुनश्च वृषभः एतयोः मध्ये मित्रता भवति। किन्तु परवर्ती समये तत्र पिङ्गलकस्य मन्त्रीपदे एव नाम पूर्वमेव शृगालद्वयम् आसीत्, एकः करटकः, अन्यमेकमस्ति दमनकः। एतौ एव विचिन्त्य किं कुर्वन्ति, एतयोः मध्ये पिङ्गलसिंहः पुनश्च सञ्जीवकः एतयोः मध्ये एव शत्रुतां सृष्टिकुर्वन्ति। अनन्तरं पिङ्गलकः सञ्जीवकमेव हत्यां करोति। परवर्ती समये दमनकः तस्य प्रधानमन्त्रीरूपेण अपि नियुक्तः भवति। एतस्मात् सन्दर्भात् प्रश्नः कीदृशः भवितुम् अर्हति, नाम वृषभस्य नाम किम् आसीत्, तत्र वृषभस्य नाम आसीत् सञ्जीवकः इति। सिंहस्य नाम किम् आसीत्, मित्रभेदानुसारं सिंहस्य नाम किम् आसीत्, तत्र पिङ्गलकः सिंहस्य नाम आसीत्। अथवा शृगालस्य नाम किम् आसीत्, करटकः इति वक्तुं शक्नुमः एव। परीक्षासु प्रश्नाः आगच्छन्ति एव। सम्पूर्णकथायाः एव सारांशः अत्र अस्ति एव, भवन्तः अपि पठितुम् अर्हन्ति एव। एतस्य PDF अहं टेलिग्राम् मध्ये प्रेषयामि, ततः भवन्तः एतस्मिन् सन्दर्भे प्राप्तुं सूचनाः शक्नुवन्ति एव। परवर्ती नाम द्वितीयतन्त्रम् अस्ति मित्रसम्प्राप्तिः इति। किं नाम अस्ति, मित्रसम्प्राप्तिः। सम्प्राप्तिः इत्युक्ते प्राप्तिः, नूतनमित्रस्य प्राप्तिः। एतदेव भवन्तः ज्ञातुं शक्नुवन्ति। प्रथमे आसीत् मित्रभेदः इत्युक्ते मित्रयोः मध्ये भेदः, द्वितीय अस्ति एव मित्रसम्प्राप्ति, मित्रयोः मध्ये नूतनमित्रस्य प्राप्ति। अत्र 6 उपकथाः सन्ति, तद्वदेव अत्र 6 उपकथाः सन्ति। पुनश्च 90+100 श्लोकाः अपि अत्र सन्ति एव। अत्र यदि भवन्तः सम्यक् रूपेण पश्यन्ति, अत्र मूषिकः, काकः, कपोतः, पुनश्च मृगः, कच्छपः एतेषां विषये वर्णना भवति एव मुख्यरूपेण। तत्र 6 कथाः अपि सन्ति, एतयोः मध्ये कथं मित्रतां भवति, एकः मित्रः अन्यमित्रस्य कथं सहायतां करोति, एतेषु विषयेषु एव अत्र चर्चा भवति एव। अत्र केचन पशुपक्षीणां चरित्रम् आधारीकृत्य एव कथा अस्ति, अतः पशुपक्षीणां नामस्मरणे स्थापयन्तु। यत् कपोतः अस्ति तस्य नाम अस्ति चित्रगिवः इति। कदाचित् प्रश्नः भवितुम् अर्हति, कपोतस्य नाम किम् आसीत्, चित्रगिवः। मूषकः अस्ति, मूषकस्य नाम अस्ति हिरण्यकः। लघु यद् काकः अस्ति, काकस्य नाम अस्ति लघु पतनकः। कुर्मः इत्युक्ते कच्छपः, कच्छपस्य नाम आसीत् मन्थरकः। पुनश्च मृगः अस्ति, मृगस्य नाम अस्ति चित्राङ्गः। एवं प्रकारेण एतेषाम् एका कथा एव भवन्तः बाल्यकाले श्रुतवन्तः इति चिन्तयामि। एकः कपोतः किं करोति, जालेन बद्धः भवति। सः नाम सम्पूर्ण कपोतगणं नीत्वा एव मूषिकस्य निकषः गच्छति, मूषिकं निकषः गच्छति। तत्र मूषिकः कपोतस्य जालस्य नाम किं भग्नं करोति एव, कर्तनं करोति।
परवर्ती समये तद्वदेव कपोतः अपि मूषिकस्य अपि सहायतां कुर्वन्ति। एवं प्रकारेण वयं बहभ्यः कथा बाल्यकाले मातृभाषा श्रुतवन्तः एव। तेषां विषये एव अत्र वर्णितः एव अस्ति एव। केवलं नामादिकम् एव स्मरणे स्थापनीयं। कपोतस्य नाम किम् आसीत् इत्युक्ते चित्रग्रीवः, मूषिकस्य नाम किम् आसीत् हिरण्यकः, काकस्य नाम किम् आसीत् लघुपतनकः, कृमस्य नाम किम् आसीत् मन्थरकः, मृगस्य नाम चित्राङ्गः इति। परवर्ती पश्यामः, मित्रभेदविषये ज्ञातवन्तः, मित्रसम्प्राप्तिविषये ज्ञातवन्तः। सम्प्रति पश्यन्तु, काकोलुकीयः, काको उलुकीयः, अतः सन्धि भवति एव, काकोलुकीयः इति। अत्र षोडश उपकथाः सन्ति, पुनश्च पञ्चपञ्चाशत् अधिक 200 श्लोकाः अपि सन्ति एव। अत्र एकः राजा अस्ति, काकः राजा, वनः अस्ति, वने एकः राजा अस्ति। काकः वनस्य किं भवति, अत्र राजा भवति। काकानामेव राजा अस्ति, तस्य नाम अस्ति मेघवर्णः इति। तस्य मन्त्री एकः अस्ति, तस्य नाम भवति स्थिरजीविः इति। स्थिरजीवी इति काकानां मन्त्री भवति एव। उल्लुकः अस्ति, उल्लुकः तस्य नाम अस्ति एव अरिमर्दनः इति। एतयोः मध्ये, अर्थात् काकः पुनश्च उल्लु, एतयोः मध्ये परम्परागतशत्रुता अस्ति। उल्लु रात्रिकाले जाग्रतः भवति, काकः दिवसे जाग्रतः भवति। अतः उल्लुकः किं करोति, रात्रिसमये काकानाम् एव यद् गृहं भवति तद् गृहं नष्टं करोति। अतः काकाः अत्यन्तं क्रोधिताः भवन्ति। परवर्ती समये स्थिरजीवी नामक काकानां मन्त्री एव वदति, अहं उल्लुकेन सह नाम मित्रतां करोमि, परवर्ती समये तस्य विनाशं करोमि। एवमेव स्थिरजीवी तत्र गच्छति, उल्लुकैः साकं मित्रतां करोति, परवर्ती समये तेषामपि हानिं करोति एव। अतः काकोलुक्य, काकः पुनश्च उल्लुक, एतयोः विषये यतोहि अत्र वर्णितः अस्ति, अतः तदनुगुणं काकोलिकीयः इति एतस्य नाम अस्ति एव। परवर्ती चतुर्थतन्त्र भवति लब्धप्रणाशः इति। लब्धप्रणाश, लब्धप्रणाशे 11 उपकथाः सन्ति, पुनश्च 20 श्लोकाः सन्ति एव। अत्र किमस्ति, प्राप्तवस्तु नष्टसम्पर्के एव अस्ति। प्रथमकथा अत्र अस्ति, मकरवानरकथातः आरम्भः भवति। यद्वयं यथा अत्र कथनस्य लब्ध इत्युक्ते प्राप्ति, प्रणाशार्थ नष्टं भवति। प्राप्ति द्रव्यं कथं नष्टं करोति, यः मूर्खव्यक्ति भवति, अज्ञानी भवति, स कथं प्राप्तद्रव्यमपि नष्टं करोति, पुनश्च यः विद्वान् व्यक्ति भवति सः गच्छन्नपि द्रव्यमपि कथं प्राप्नोति, एतयोः विषये अत्र वर्णितः अस्ति एव। मकरवानरकथा भवन्तः जानन्ति एव, एकः मकरः भवति, पुनश्च एकः वानरः भवति। उभयोः मध्ये सम्यक् बन्धुता भवति। मकरः जम्बूवृक्षे एव निवसति, सः सर्वदा वानराय किं ददाति, जम्बूफलं ददाति। मकरः स्वयं खादति, तस्य पत्नी मकरी अस्ति, तस्य कृते अपि सा ददाति। एकदा सा मकरी वदति, यः प्रतिदिनं जम्बूफलं खादति तस्य हृदयं कियत् मधुरं भवेत्, अतः तस्य हृदयम् अहम् इच्छामि। एतत् कथा तु श्रुतवन्तः इति चिन्तयामि। अस्तु, अत्र मकरस्य नाम किम् अस्ति, करालमुख इति मकरस्य नाम अस्ति, पुनश्च वानरस्य नाम किम् अस्ति, रक्तमुख इति। वानरस्य नाम अस्ति रक्तमुख। यस्मिन् वृक्षे विषये वर्णितः अस्ति सः वृक्षः भवति जम्बूवृक्षः इति। अतः एतेषां नाम एव स्मरणे स्थापनीयमेव। कथा तु पूर्वं भवन्तः श्रुतवन्तः एव, अतः अधिकं तत्र चर्चां न करोमि। साक्षात् तत्र ये खलु 75 कथाः सन्ति, तान् कथान् एकवारम् एकमेकं प्रतिदिनं कथमेव अग्रे श्रावयामि इति चिन्तयामि एव। अन्तिमम् अस्ति, अन्तिमं तत्र तन्त्रमस्ति अपरिखीतकारकम्। एकवारमेव नाम तन्त्रस्य नाममेव स्मरन्तु, अनेन ज्ञानं भवति एव। अपरिखीतकारकम् अर्थात् बुद्धिविहीनकारकं, सम्यक् रूपेण न चिन्तनं कृत्वा यद् कार्यं भवति तदेव अस्ति अपरिखितं कारकम् इति। अत्र अपरिखित अर्थात् अन्तिमसत्रे 14 उपकथाः सन्ति, पुनश्च 98 श्लोकाः सन्ति एव। अत्र किं वदति, सः विचारपूर्वकं सम्यक् रूपेण चिन्तनं कार्यं करणीयं, स्वेच्छया करणीयम् एव। अत्र मुख्यरूपेण मणिभद्र आख्य नाम कश्चन वणिकः भवति। सः एकवारं किं करोति, धनलोभेन एकस्य जैनसन्यासी अस्ति तस्य हत्यां करोति। अस्मिन् विषये अत्र अधिकाधिकवर्णनं भवति। एकवारं सः मणिभद्र नामक एकः वणिकः स्वप्नं पश्यति, स्वप्ने सः पश्यति एकः जैनसन्यासी आगच्छति, तस्य समीपे एव धनम् अस्ति, सः यदा तं नाम हत्यां करोति तथा धनं प्राप्नोति इति। तद्वदेव सः अग्रे अपि कार्यं करोति। एकं जैनसन्यासी निकषं गच्छति,
तत्र सः पश्यति तस्य पात्रे किञ्चित् धनम् स्वर्णमस्ति, तस्य हत्यां करोति, किन्तु प्रकृतपक्षे तस्य सविधे धनं न भवति एव। अनन्तरं राजा तद् वणिकमेव मृत्युदण्डं ददाति एव। अतः अत्र बुद्धेः प्रयोगं न कृत्वा एव सः एवं कार्यं कृतवान्, अतः सः मृत्युं प्राप्नोति। अन्यमेकं कथां तु प्रायः श्रुतवन्तः इति चिन्तयामि। एका ब्राह्मणी भवति, तस्य एकः पुत्रः भवति। बाल्यात् अपि सः अपि एकं नकुलमपि पालयति। एकदा स्वपुत्रस्य समीपे नकुलं त्यक्त्वा गच्छति। आगमनसमये पश्यति नकुलः रक्तेन एव जर्जरितः भवति। सः चिन्तयति यत् नकुलः एव तस्य पुत्रस्य हत्याम् अकरोत् इति। अनन्तरं सः पात्रेण एव नकुलस्य हत्यां करोति। अनन्तरं यदा सः गच्छति तदा सः पश्यति पुत्रः क्रीडति, समीपे सर्पः अस्ति। अनन्तरं सः एतत् सर्वं विचिन्त्य एव अत्यन्तं दुःखं करोति। अतः कथनस्य अभिप्रायः अत्र अस्ति, यत्किमपि कार्यं करणीयं तद् सम्यक् रूपेण विचिन्त्य एव करणीयम् इति। एतदासीत् एव पञ्चतन्त्रसम्पर्के पञ्चतन्त्रस्य पञ्चानां तन्त्राणां विषये वयं चर्चां कृतवन्तः, मङ्गलाचरणं विषये चर्चां कृतवन्तः, कति श्लोकाः सन्ति, कति कथाः सन्ति, एतेषु विषयेषु अपि चर्चा सञ्जाता एव। अग्रिमेषु दिनेषु वयं प्रतिदिनम् एकमेकं पञ्चतन्त्रस्य कथमपि अत्र आलोचनां कुर्मः। परीक्षोपयोगी ये प्रश्नाः सन्ति तेषां सम्पर्के अपि चर्चां कुर्मः। इतोपि केषु विषयेषु भवन्तः पठितुम् इच्छन्ति तदपि कामेण्ट् बाक्स् मध्ये निश्चयेन वदन्तु। पुनः मिलामः, तावत्पर्यन्तं विरमामि। जयतु संस्कृतं, जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।